दिशाञ्चपदे नमो नमो ऋषेभ्यो वैकेशेभ्यः वसूनामदे नमो नमः सत्येन्द्राय द्विगीपदे पदीनां पदे नमो नमो हरिराय उपवीदिने भूतानां पदे नमो नमो मृदाय व्याधिनेनानां पदे नमो नमो भवते जगदां पदे नमो नमो रुद्राय क्षेत्राणां पदे नमो नमो सूर्याय देवनानां पदे नमो नमो लोहिताय त्रिवेक्षाणां पदे नमो नमो भुवन्देवाय योगीनां पदे नमो नमो भद्रेवाणिदायक्षाणां पदे नमो नमो चैर्गोकाय ग्रन्थदेवतीनां पदे नमो नमः कृष्णाय ते आदावते सुतां पदे नमो नमः समानाय व्याधिनां व्याधिनां पदे नमो नमो कुमाय सेनानां पदे नमो नमो निचेरवे परिचराय अरण्यानां पदे नमो नमो पञ्चदे परिपञ्चदे सायूनां पदे नमो नमो निगंधे तस्कराणां पदे नमो नमः रायव्योजकां पदे नमो नमो विभिन्नानां पदे नमः नमो नमो दीदी बोल रहे हैं, नमो नमो विषेभ्यो विषमदिवचो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिवचो नमो नमो हृदेभ्यो हृदेभ्यो नमो नमः दिव्यः सङ्ग्रहेभ्यो नमो नमो महद्वर्गेभ्यो नमः नमः नमो नमः कुलालेभ्यः कर्मालेभ्यो नमो नमो निघातेभ्यः बुद्धिरेभ्यो नमो नमः स्वदिभ्यो मृगेभ्यो नमो नमः नमो नमो भवाय जगदाय नमः सर्वाय बुद्धे नमो नीलग्रीवाय सकण्ठाय नमः कपटिने दुर्गेशाय नमः सहस्राक्षाय तरुणे नमो कृष्णाय नमो वीरसमाय नमो रुद्राय वामनाय नमो बृहते च वर्गीयसे नमो वृद्धाय च बुद्धे नमो ज्ञाय च प्रथमाय नमः सुरेशाय नमः शीघ्राय शीघ्राय नमो उर्म्याय च अवसन्याय नमो नाभ्याय च द्विभ्याय नमो त्रैकाय नमः पूर्वजाय च प्रजाय नमो मध्यमाय च मुगलवाय च नमो कन्याय च बुद्ध्याय च नमः सौभ्याय च सौभ्याय नमो जाम्याय च जम्याय नमः सौभ्याय च अवसन्याय च मृदाय च कन्याय च नमो मन्याय च सर्वाय च पुत्राय नमः सुलेनाय च सुताय नमः सुराय च भवेदिने च नमो वेद्मिने च कवचिने च नमो पार्विणे च वरुदिने च नमः सुधाय च विजयाय च नमः सुतव्याय च हन्याय च नमो सुतवे च प्रजाय च नमो निगंगने च सुतवे च निगवे च युधे नमः स्वाय च सुतवे च नमः श्रेयाय च व्याय नमः काव्याय च दिव्याय नमः वल्याय च श्रियाय नमो नादेयाय च वैसन्नाय भूम्याय च प्रियाय च नमो विद्याय च प्रियाय च नमो मेघ्याय च विद्याय नमो प्रज्ञाय च प्रज्ञाय च नमो वाचाय च श्रेष्ठाय च नमो सुराय च वासुवाय च नमः सोमाय च रुद्राय च ताम्राय च अर्धाय च नमः संगवे च प्रदेश मुकुराय च भीमाय च नमो देवराय च नमो अंगेशाय नमो विचेभ्यो वर्गेशेभ्यो नमः ताराय नमः संभवाय च भवाय च नमः शङ्कराय च वैश्वराय च नमः शिवाय च नमः पार्थाय च पार्थाय च नमः प्रसन्नाय च उत्तरणाय च वीर्याय च गुल्याय च नमः राजाय नमः कुशलाय च नमः करुणे च हृदय च नमः दुर्गाय च मोक्षाय च मोक्षाय च हृदयाय च मोक्षाय च नमः काट्याय च गणेशाय नमः श्रियाय च प्रियाय नमः बाहुभ्याय च श्रियाय च नमो लोभ्याय च लोभ्याय च मोर्याय च सूर्याय च नमः पर्णाय पर्णसाय च कुमाराय च विदे च मागिदे च प्रगते च नमो त्रिभुजवो नमो नमो भागिदेभ्यो देवानां गुरुदेभ्यो नमो विष्णुभ्यो नमो विष्णुभ्यो नमः देव्याय साम्प्रदानामेकं नामाभेर्मारों मोचना किञ्चना महोदय नमस्ते सहस्रो भावोत्वे सामी सानो भगवा पराचीना मुखाकृतिय संख्याता सहस्राण्येतादि भूम्यां देव्यां धर्मान् अस्मिन् भवानी देव्यां सहस्रयोजनेव धर्मान् नमो दुर्गेभ्यो जय दिविजेकं बलिकमिकवाचेभ्यो दश प्राचीर्दश। दक्षिणा दश प्रतीचेर्दशोर्दीचेर्दशोर्वाहादेभ्यो नमो अस्तु ते वन्तु ते नो मृडयन्तु ते दन्तिमोदशनो द्वेक्षितमेकाञ्जं नमो दुर्गेभ्यो जन्तरिचे जयकम्बातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेर्दशोर्दीचेर्दशोर्वाहादेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिमोदशनो द्वेक्षितमेकाञ्जं वेदमः नमो दुर्गेभ्यो जयकामन्यमिकवादेभ्यो दश प्राचीर्दश दश दक्षिणा दश प्रतीचेर्दशोर्दीचेर्दशोर्वाहादेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिमोदशनो द्वेक्षितमेकाञ्जं वेदमः हरि ओम उक्तमे सूनारमे भयतमे रसतमे कृतन्तमे मधुतमे सकृतमे सप्रीतितमे कृतितमे वृटितमे जत्रञ्च महोद्र्यञ्च मे जुगेन गवन्तं वैश्वमे राय च मे पुत्रञ्च मे भुजित मे प्रभुज मे प्रभुज मे पूर्णञ्च मे मे पूर्णतरञ्च मे भूयवञ्च मे चितञ्च मे नञ्च मे सुच मे जिग्नेन कल्पन्तं विदञ्च मे व्यञ्च मे भूतञ्च मे भविष्यच मे सुगञ्च मे सुपदञ्च वर्धञ्च वर्धित मे कृतञ्च मे कृत मे मृत मे सुमत मे जिग्नेन कल्पन्तं प्रिय च मे जवाच मे मागाच मे तिलाच मे मधुगाच मे कल्वाच मे प्रियङ्गवच मे नवच मे श्यामाकाच मे नीवाराच मे गोधूमाच मे मसूराच मे जिग्नेन कल्पन्तं। हरि ओम। जय।